भवकथामृतम् तप्तजीवन कविभिरीडितम् कल्मषापहम् श्रवणमङ्गलम् श्रीमदाततम् भुवि गृणन्ति ये भूरिदाजना। श्री रामकृष्ण वॉज अ लिविंग एम्बॉडीमेंट ऑफ गॉडलीनेस। His sayings are not those of merely learned man, but are pages from the book of life. Mahendranath Gupta, or M, has recorded his sublime utterances with stenographic precision. Sri Ramakrishna Kathamrut, or the Gospel of Sri Ramakrishna, contains the conversation of Sri Ramakrishna from February 1882. To 1886 during M's visits. This book is translated into several languages. Dr. Rupa, retired professor and head of Sanskrit department of Maharaja Mahavidyalaya of Mysuru and president of Mysuru Sanskrit Pratishthanam Mysuru, has translated it into Sanskrit. Ramakrishna Math Kamarpukur is presenting the selected portion from this book in audio and video format for the benefit of devotees. Hope you will enjoy hearing God's words in Deva Bhasha. Shri Gurudev Shri Ramakrishna Amrutam. Rachayitri Dr. Rupa Mysuru. Shashtra Bhaga चैत्र शुक्ल चतुर्दशी भानुवासर प्राणकृष्ण गृहे श्रीरामकृष्ण स्वभक्त सह कलकत्तास्थ प्राणकृष्ण मुखर्जे गृहस्य बैठकखानायां उपविष्टवान् अस्ति। समय अपराह्णे एकवादनं वा द्विवादनं वा स्यात्। कैप्टन विश्वनाथस्य गृहमपि समीपे एव अस्ति। परमहंसस्य इच्छा अत्र किञ्चित् कालं विश्राम्य अनन्तरं कैप्टन गृहं गत्वा तदनन्तरं कमलकुटीरं गत्वा केशवसेन द्रष्टव्ये इति। बैठकखानायां प्राणकृष्णस्य प्रतिवेशिनः तस्य इतोपि अनेक स्नेहिताः च उपविष्टवन्तः सन्ति। सर्वे परमहंसस्य वचनं श्रोतुम् उत्सुकाः सन्ति। श्री रामकृष्णः देवः तस्य ऐश्वर्यं च एतत् जगत् देवस्य ऐश्वर्यं जनाः तस्य ऐश्वर्येण मोहिताः भूत्वा सर्वं विस्मरन्ति। एतत् ऐश्वर्यं यस्य तं न अन्विष्यन्ति। कामकाञ्चनयोः सुखाय सर्वे उत्कण्ठन्ते किन्तु ताभ्याम् अधिकं दुःखं भवति अधिका अशांति ही भवति। एष संसारः विशालाक्षाः आवर्तवत्। विशालाक्षी इति कामारपुकुर समीपस्था नदी। यदि कापि नौः तस्मिन् आवर्ते लग्ना भवति तर्हि तया ततः बहिः आगन्तुं नैव शक्यते। अपि च एषः संसारः कंटककुञ्जः इव। अत्र लग्नः एकस्मात् कंटवात् मोचितः भवति चेत् अपरेण कंटकेन विद्धः भवति। कश्चन भक्तः तर्हि संसारात् मोक्तुम् उपायः कः? श्री रामकृष्ण साधुसंगः प्रार्थना च। वैद्यस्य साहाय्यं विना रोगस्य निवारणं न शक्यते। कदाचित् एकस्मिन् दिने साधुसंगकरणम् अपर्याप्तम्। साधुसंगः सर्वदा आवश्यकः। भक्तः साधुसंगात् कः उपकारः भवति?
श्री रामकृष्ण। साधु संगह भगवत अनुरागम जनयति, भगवत कामनाम जनयति, व्याकुलता न भवति चेत भगवान न लभ्यते। साधु संग यथा यथा क्रियते तथा तथा भगवता कृते प्राणाः उत्कंठन्ते। गृहे कस्यचित् असौख्यं भवति चेत् तस्य निवारणं कथमिति मनः सर्वदा उत्कंठितं भवति किल। तथा यथा नष्टोद्योग व्यक्तिना व्याकुलतया एकस्मात् आफिस तः अपरं आफिस प्रति अटनं क्रियते तथा साधु संगात् सत्सद् विचार वर्धते। देवः एव सत् इति उक्ते सत्यः नित्यः। एतत् जगत् असत् इति उक्ते असत्यम् अनित्यम्। यदि मनः असद् वस्तुषु प्रवर्तते तर्हि मनुष्यः सपति सत्सद् विचारे प्रवृत्तः भवेत्। गजः अन्येषां वने विद्यमानानि कदलसस्यानि दृष्ट्वा तानि प्रति स्वस्य शुण्डां प्रसारयति चेत् हस्तिपकः अंकुशेन तस्य नियंत्रणं करोति। प्रतिवेशी महाशय, मनुष्ये पापबुद्धि किमर्थं भवति? श्री रामकृष्णः, भगवतः सृष्टौ सर्वम् अस्ति। साधुन् सह एव सृष्टवान् अस्ति, दुष्टान् अपि सह एव सृष्टवान् अस्ति। सद्बुद्धिदाता अपि सह एव, दुर्बुद्धिदाता अपि सह एव। प्रतिवेशी, तर्हि पापकार्यस्य उत्तरदायित्वम् अस्माकं न किल? श्रीरामकृष्ण, देवस्य नियमः, पापं क्रियते चेत् तस्य फलम् अवश्यम् अनुभोक्तव्यम्। मरीचिका खाद्यते चेत् मुखे कटुता न भवति वा? मथुर बाबू यौवने किं किम् अपि कृतवान् आसीत्, अतः तत् फलत्वेन अन्तिमकाले रोगम् अनुभूतवान्। यौवनावस्थायां क्रियमाणं पापकृत्यं न ज्ञायते। कालीदेवालये पाकार्थं स्थूलकाष्ठ उपयुज्यते। काष्ठ आर्द्र भवति चेदपि स आरम्भे सम्यक् ज्वलति, तस्मिन् जलमस्ति इव नैव भासते। किन्तु पर्याप्तमात्रेण ज्वलन अभ्यन्तरे जलं तस्य काठस्य अग्रे आगत्य अन्ते चोय चोय इति तज्जलं काष्ठात् बहिः आगत्य चुल्लिं निर्वापयति। अतः कामक्रोधलोभानां विषये अतीव सावधानता भवेत्। उदाहरणार्थं हनुमन्तं स्वीकुरु। सः कुपित भूत्वा लंकायै अग्निं स्थापितवान्। अन्ते अशोकवने सीता अस्ति किल इति तस्मिन् विचार आगतः। का गतिः? तस्यै किमपि भवति चेत् का गतिः इति सः क्षुब्धः अभवत्। प्रतिवेशी, देवः किमर्थं दुष्टान् सृष्टवान्? श्रीरामकृष्णः, तस्य इच्छा, तस्य लीला। अंधकारस्य आवश्यकता अपि अस्ति। अंधकार प्रकाशस्य महत्वं अतीतोपि अधिकं प्रकाशयति। कामक्रोधलोभा दुष्टा इति तु सत्यं। महापुरुषाणां निर्माणं कर्तुम् एते सृष्टा सन्ति। इन्द्रियाणां जयेन मनुष्य महापुरुषः भवति। जितेन्द्रियः किं वा न साधयति? भगवत कृपया सह भगवत साक्षात्कारमपि लभते। अपि च अन्यया दृष्ट्या पश्य। कामस्य द्वारा एव तस्य सृष्टेः लीलायाः अनुवर्तनं भवति। दुष्टानां आवश्यकता अपि अस्ति। कदाचित् कस्यचित् एस्टेटस्य जनाः दुराचारं कृतवन्तः। भूस्वामिना तत्र गोलोक चौधरी प्रेषणीय अभवत्। सः कीदृश निर्दयी इत्युक्ते तस्य नाम श्रुत्वा एव जनेषु कंपनम् आरब्धम्। एकैकस्य अपि आवश्यकता अस्ति। कदाचित् सीतारामम् उक्तवती, राम
अयोध्यास्थं प्रत्येकं गृहं राजप्रासादवत् भवति चेत् सम्यक् भवति। बहूनि भग्नानि जीर्णानि गृहाणि सन्ति इति। तदर्थं राम उक्तवान्, सीते सर्वाणि गृहाणि सुन्दराणि भवति चेत् भवनं समीकर्तॄणां गतिः का इति। प्रतिवेशी, महाशय संसारस्थः भगवत साक्षात्कारं प्राप्तुं शक्नोति वा? श्री रामकृष्ण, निश्चयेन शक्नोति, किन्तु तदर्थं मया सूचितवत् तेन सर्वदा साधुसंग करणीय, प्रार्थना करणीया, भगवतः कृते रोदितव्यम्, मनसः सर्वेषां कल्मषाणां अपगत मन अंतरं तस्य दर्शनं लभते। मनः मृतश्लिष्ट शूचिवत्, देवः अयस्कांतवत्, सूचितः मृदः अपगमनावधि सूचि अयस्कांतेन सह ऐक्यं प्राप्नुं न शक्नोति। भगवत अर्थं रोदनेन मनसः मल अपगच्छति। सूचि श्लिष्ट मृत इव काम क्रोध लोभ पाप बुद्धयः। सूचि प्रमार्जते चेत् तस्यै श्लिष्टा मृत अपगच्छति। तदा झटिति अयस्कांतः शुचिं समाकर्षति। तथा एव शुद्धं मनः देवेन समाकृष्टं भवति। तदा मनः भगवतः दर्शनं प्राप्नोति। भगवत साक्षात्कारार्थं चित्तशुद्धिः भवेत्। संसारस्थेन भगवतः साक्षात्कारं प्राप्तुं किमर्थं न शक्यते? तदर्थं मया सूचितवत् साधुसंग करणीय, भगवद् अर्थं व्याकुलतया रोदनीयम्, निर्जन प्रदेशे वास करणीयः। प्रतिवेशी, तर्हि संसारिणः अपि मुक्तिं प्राप्नुवन्ति वा? श्री रामकृष्ण, सर्वे अपि मुक्तिं प्राप्नुवन्ति, किन्तु मुक्तिं प्राप्तुं गुरोः उपदेशानुसारं आचरणीयम्। मुक्तिलाभार्थं बहुकाल भवति, प्रायशः बहूनां जन्मनाम् अन्तरं मुक्तिः लभते। जनकादयः सांसारिककार्याणि अपि कृतवन्तः, किन्तु ते मनसि देवं निधाय तानि कार्याणि कृतवन्तः। नर्तकी शिरसि घटान् निधाय नृत्यति किल, तथा पश्चिमभारतस्य महिलाः जलघटं मस्तके उढ्वा वदन्त्य हसन्त्य चरन्ति यत् तत् न दुष्टवान् वा त्वम्? प्रतिवेशी, गुरुपदेशस्य विषये भवान् इदानीम् उक्तवान् खलु, अस्माभिः गुरुः कथं प्राप्तव्यः? श्रीरामकृष्ण, सर्वे गुरुः भवितुं न शक्नुवन्ति, केवलं अवतारपुरुषः एव गुरुः भवितुं शक्नोति। देवः एव युगे युगे गुरुरूपेण अवतरति। ज्ञानम् इत्युक्ते किम्? देवः एक एव कर्ता, अन्ये सर्वे अकर्तारः इति एतत् एव ज्ञानम्। अहं कर्ता न, अहं केवलं भगवतः यन्त्रमात्रम्। तदर्थम् एव अहं वदामि, मातः त्वं यन्त्रिणी, अहं यन्त्रम्। त्वं गृहिणी, अहं गृहम्। त्वं चालिका, अहं वाहनम्। त्वं यथा चालयसि तथा चलामि। त्वं यथा वादयसि तथा वदामि। अहं न, अहं न, त्वं त्वम् इति। परमहंसः प्राणकृष्णगृहात् कैप्टन विश्वनाथस्य गृहं गत्वा ततः कमलकुटीरं गच्छन् अस्ति। तब कथामृतम् तप्त जीवन कविभिरीडितम् कल्मषापहम्।